शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। शतमानं भवति शतमानमिति शतमानं भवति शतायुः शतायुः पुरुषः शतायुरिति शत आयुः पुरुषः शतेन्द्रियः शतेन्द्रिय आयुषी शतेन्द्रिय इति शत इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतितिष्ठति तिष्ठतीति तिष्ठति। ॐ शतमानं भवति भवति शतमानगं शतमानं भवति शतायुः शतायुर्भवति शतमानगं शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुः शतायुर्भवति भवति शतायुः पुरुषः पुरुषः शतायुर्भवति भवति शतायुः पुरुषः शतायुः पुरुषः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतायुरिति शत आयुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः पुरुषः शतेन्द्रियः आयुष्यायुषि शतेन्द्रियः पुरुषः पुरुषः शतेन्द्रियः आयुषी शतेन्द्रिय आयुष्यायुषि शतेन्द्रियः शतेन्द्रियः आयुष्येवैवायुषि शतेन्द्रियः शतेन्द्रियः आयुष्येव शतेन्द्रिय इति शत इन्द्रियः आयुष्येवैवायुष्यायुष्येवेन्द्रिय इन्द्रिय एवायुष्यायुष्येवेन्द्रिये एवेन्द्रिय इन्द्रिय एवैवेन्द्रिये प्रतिप्रतीन्द्रिय एवैवेन्द्रिये प्रति इन्द्रिये प्रतिप्रतीन्द्रिय इन्द्रिये प्रतितिष्ठति तिष्ठति प्रतीन्द्रिय इन्द्रिये प्रतितिष्ठति प्रतितिष्ठति तिष्ठति प्रतितिष्ठति तिष्ठतीति तिष्ठति। ॐ शान्ति शान्ति शान्तिः। ॐ ये देवादिविभागा इति कृष्णाजिनमवदूनोतीम एवास्मै लोकात् प्रेता अभीष्टा भवन्ति। ये देवादिविभागाः दिविभागा इति दिविभागाः इति कृष्णाजिनमिति कृष्ण अजिनम् अवधूनोति धूनोति मे इम एवास्मै लोकाः प्रेता अभीष्टा भवन्ति। अभीष्टा इत्यभीष्टाः भवन्तीति भवन्ति। ॐ
ये देवा देवा ये देवा दिविभागा दिविभागा देवा ये देवा दिविभागाः देवा दिविभागा दिविभागा देवा देवा दिविभागा इति दिविभागा देवा देवा दिविभागा इति दिविभागा इति दिविभागा दिविभागा इति कृष्णाजिनं कृष्णाजिनमिति दिविभागा दिविभागा इति कृष्णाजिनं दिविभागा इति दिविभागाः इति कृष्णाजिनं कृष्णाजिनमिति कृष्णाजिनमवाव कृष्णाजिनमिति कृष्णाजिनमव कृष्णाजिनमवाव कृष्णाजिनं कृष्णाजिनमवधूनोति धूनोत्यव कृष्णाजिनं कृष्णाजिनमवधूनोति कृष्णाजिनमिति कृष्णा अजिनम् अवधूनोति धूनोत्यवावधूनोति म इमे धूनोत्यवावधूनोति मे धूनोति म इमे धूनोति धूनोति म एवैवे मे धूनोति धूनोति म एव इम एवैवेम इम एवास्मा अस्मा एवेम इम एवास्मै एवास्मा अस्मा एवैवास्मै लोका लोका अस्मा एवैवास्मै लोकाः अस्मै लोका लोका अस्मा अस्मै लोका प्रेता प्रेता लोका अस्मा अस्मै लोका प्रेताः लोका प्रेता प्रेता लोका लोका प्रेता अभीष्टा अभीष्टा प्रेता लोका लोका प्रेता अभीष्टा प्रेता अभीष्टा अभीष्टा प्रेता प्रेता अभीष्टा भवन्ति भवन्त्यभीष्टा प्रेता प्रेता अभीष्टा भवन्ति अभीष्टा भवन्ति भवन्त्यभीष्टा अभीष्टा भवन्ति अभीष्टा यद्यभीष्टाः भवन्तीति भवन्ति ॐ शान्ति शान्ति शान्तिः ॐ